सत्यम यशः श्रीमयि श्री श्रेतां स्वाहा। ॐ वाम आसेतु ॐ नतो मे प्राणोस्तु ॐ अक्ष्णोर्मे चक्षुरस्तु ॐ कर्णयोर्मे श्रोत्रमस्तु ॐ बाहोर्मे फलमस्तु ॐ भूरोर्मवोजोस्तु ॐ अरिष्ठानि मेङ्घानि तनुस्तन्मा मे सह सन्तु। सवितर्धुरितानि परासुव यद्भद्रं तन्नः सुव हिरण्यगर्भसमवर्तताग्रे भूतस्य जातः पतिरेकः आसीत् सदाधार पृथिवीं ज्यामुते मां कस्मै देवाय हविषा विधेम। शम्यस्य देवाः यस्येच्छायामृतं यस्य मृत्युः स्मै देवाय हविषा विधेम। यः प्राणतो निमिषतो महित्वैकैध्राजा जगतो बभूव ययीषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय शा विधेम। द्योरुग्रा पृथिवी च दृढा येन स्वस्थवितं येन नाकः यो अन्तरिक्षे रजसो विमानः स्मै देवाय हविषा विधेम। प्रजापतेन त्वधेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीनां। स नो बन्धुर्जनिता सविधाता धामानि वेदभुवनानि विश्व यत्र देवामृतमानशानास्तृतीये धामन्नध्यैरयन्त। अग्नेनयसुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् भ्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेम।